एकवर्षपर्यन्तं सः बेळगावीं गत्वा कार्यं कृतवान्। एवमेव अभवत्। यदा इदानीं तु कार्यं बेळगावीनगरे हुब्बळ्ळि धारवाडनगरे तु ऊर्जाकेन्द्रमिव कार्यं इदानीं बिजापुरनगरे नास्ति वा इति, परन्तु हुब्बळ्ळि बेळगां मध्ये तथा किञ्चित् न्यूनमेव अस्ति। तत्र अनेक कारणानि अपि सन्ति। अहं तदा प्राध्यापकः आसम्, तदा समूहः आसीत्, छात्राः आसन्, सर्वमपि व्यवस्था अपि अस्माकं हस्ते आसीत्। पुनः अस्माकं पृष्ठभागे सिद्धेश्वर स्वामिनः अपि आसन्, ते अपि दिवङ्गतः। एतानि कारणानि परन्तु विजयपुर तु सम्यक् अस्ति इति मन्ये। वयं सर्वे मिलित्वा करणीयं कार्यम् इत्युक्ते बीदर्-गुल्बर्गा मध्ये किमपि कार्यकर्तॄणाम् अभावः अधिकः, किमपि कृत्वा